उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्धन्तं घोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घार्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव तम्बजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयी जयवर्धनः पञ्चाननः परम् ब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखोज्ज्वालमालो महाज्वालो महाप्रभुः निटलाक्षः सहस्राक्षो दुर्निरीक्ष्यप्रतापनः महादंष्ट्रायुधः प्राज्ञः चण्डकोऽपि सदाशिवः हिरण्यकशपध्वंसी दैत्यधानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालाश्च विकर्ता सर्वकर्तुकः सिंशुमारास्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्याश्च अच्युतः कविमाधवः अदोक्षदोक्षरः सर्वो वनमारीवरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रोणकास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञ सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रणखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्त शरणागतवत्सलः उदारकीर्तिपुण्यात्मा महात्मा चण्डविक्रमः वेदस्य प्रबोध्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगत्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायोद्विरूपभृत् परमात्मा परं ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं श्रीमन्नृसिंहस्य नाम्नामष्टोत्तरं शतं त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्।